ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಈ ಶನಿವಾರ ತುಂಬಾ ಶಕ್ತಿಶಾಲಿ ಹಾಗೂ ಅಪರೂಪದ ಶನಿವಾರ. ಕಾರಣ ಏನಂದ್ರೆ, ಇವತ್ತು ಆಷಾಢ ಮಾಸದ ಮೂರನೇ ಶನಿವಾರದ ದಿನ ಶ್ರವಣ ನಕ್ಷತ್ರ ಬಂದಿದೆ. ಜೊತೆಗೆ ಇವತ್ತು ಪ್ರೀತಿ ಯೋಗವೂ ಇದೆ. ಹಾಗಾಗಿ ಇವತ್ತು ನಾವು ಶೌನಕ ಮುನಿಗಳು ಹೇಳಿದ ಶ್ರೀ ವಿಠ್ಠಲ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಈ ಮಂತ್ರ ತುಂಬಾ ಶಕ್ತಿಶಾಲಿಯಾಗಿದೆ ಮತ್ತು ಈ ಮಂತ್ರವು ಮಹಾಮಂತ್ರ ಎಂದು ಈ ಮಂತ್ರದಲ್ಲೇ ಹೇಳಲಾಗಿದೆ. ಈ ಮಂತ್ರವು ಹಲವಾರು ಫಲಗಳನ್ನು ಕೊಡ್ತದೆ. ಆದ್ರೆ ಕೆಲವು ಫಲಗಳು ಹೀಗಿವೆ. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಪೂರ್ತಿ 108 ಬಾರಿ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಜೀವನದಲ್ಲಿರುವ ಎಲ್ಲಾ ಚಿಂತೆಗಳು ಅಪಹರಣವಾಗಿ ಹೋಗ್ತವೆ, ಅಂದರೆ ನಾಶವಾಗಿ ಹೋಗ್ತವೆ. ಸಕಲ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. ಕಾಮಿತ ಫಲಗಳು, ಅಂದರೆ ಆಸೆಪಟ್ಟ ಫಲಗಳು ದೊರೆಯುತ್ತವೆ. ಶನಿದೋಷ ಪರಿಹಾರವಾಗ್ತದೆ. ಎಲ್ಲಾ ರೀತಿಯ ಭಯ ದೂರವಾಗ್ತದೆ. ಪಾಪನಾಶವಾಗಿ ಹೋಗ್ತದೆ ಮತ್ತು ಮಾಡುವ ಎಲ್ಲಾ ಕೆಲಸದಲ್ಲಿ ಗೆಲುವು ಸಿಗುತ್ತದೆ. ಈ ಲೋಕದಲ್ಲಿ 99% ಜನ ಮಾಯೆಯ ವಶದಲ್ಲೇ ಇರ್ತಾರೆ. ಯಾಕೆ ಅಂತ ಈ ಕತೆ ಕೇಳಿದ ಮೇಲೆ ನಮಗೆ ಗೊತ್ತಾಗ್ತದೆ. ತುಂಬಾ ಯುಗಗಳ ಹಿಂದೆ ಮಾಯೆಯವರು ಶ್ರೀ ವಿಷ್ಣು ದೇವರ ಬಳಿಗೆ ಬಂದು ಹೇಳಿದ್ರು, "ಶ್ರೀ ವಿಷ್ಣು ದೇವರೇ, ಭೂಮಿಯಲ್ಲಿ ನನಗೆ ಕೆಲಸ ಮಾಡಲು ಕಷ್ಟವಾಗ್ತದೆ ಮತ್ತು ಬೇಜಾರಾಗ್ತದೆ. ಯಾಕಂದ್ರೆ ಭೂಮಿಯಲ್ಲಿ ಯಾರೂ ನನ್ನ ವಶದಲ್ಲಿ ಇಲ್ಲ" ಎಂದು. ಅದಕ್ಕೆ ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಹೇಳಿದ್ರು, "ಹಾಗಾದ್ರೆ ಇನ್ನು ಮುಂದೆ ನಾನು 50 ಅಂಶಗಳಿಂದ ಜನರನ್ನು ನನ್ನ ಕಡೆಗೆ ಎಳೆದುಕೊಳ್ಳುತ್ತೇನೆ ಮತ್ತು ನೀವು 50 ಅಂಶಗಳಿಂದ ಜನರನ್ನು ನಿಮ್ಮ ಕಡೆಗೆ ಎಳೆಯಿರಿ" ಎಂದು. ಅದಕ್ಕೆ ಮಾಯೆಯವರು ಹೇಳಿದ್ರು, "ದೇವರೇ, ನೀವು 50 ಅಂಶಗಳಿಂದ ಜನರನ್ನು ನಿಮ್ಮ ಕಡೆಗೆ ಎಳೆದುಕೊಂಡರೆ ಎಲ್ಲರೂ ನಿಮ್ಮ ಕಡೆಗೆ ಬರುತ್ತಾರೆ. ಆಗ ನಾನೇನು ಮಾಡಲಿ?" ಎಂದು. ಅದಕ್ಕೆ ಶ್ರೀ ವಿಷ್ಣು ದೇವರು, "ಹಾಗಾದ್ರೆ ಇವತ್ತಿನಿಂದ ನೀವು 99 ಅಂಶದಿಂದ ಜನರನ್ನು ಎಳೆಯಿರಿ ಮತ್ತು ನಾನು ಒಂದು ಅಂಶದಿಂದ ಜನರನ್ನು ನನ್ನ ಕಡೆಗೆ ಎಳೆದುಕೊಳ್ಳುತ್ತೇನೆ" ಎಂದು ಹೇಳಿದರು. ಈ ಕಾರಣದಿಂದಲೇ ಭೂಮಿಯಲ್ಲಿ ತುಂಬಾ ಜನರು ಮಾಯೆಯ ಅಧೀನರಾಗಿಯೇ ಇರುತ್ತಾರೆ. ಆದರೆ ಯಾರು ಭಕ್ತಿ ಮಾಡ್ತಾರೋ, ದೇವರು ಅಂಥ ಭಕ್ತರನ್ನು ತಮ್ಮ ಕಡೆಗೆ ಎಳ್ಕೊಳ್ತಾರೆ. ಮಾಯೆಯ ಅಧೀನರಾಗಿ ಏನೂ ಸಿಗುವುದಿಲ್ಲ, ಸಿಗುವುದು ಬರೀ ಕಷ್ಟವೇ. ಆದರೆ ದೇವರ ಅಧೀನರಾದರೆ ಮೋಕ್ಷ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ಎಲ್ಲ ರೀತಿಯ ಕಷ್ಟಗಳಿಂದ ಶಾಶ್ವತವಾಗಿ ಮುಕ್ತಿ ಸಿಗ್ತದೆ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಈ ಮಂತ್ರವನ್ನು ರಚಿಸಿದವರು ಯಾರು ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಡಿ ಅಭಿರಾಮಿ ಭಟ್ಟಾರವರು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ವೆಂಕಟನಾರಾಯಣ ರಂಗಪ್ಪ. ವೆಂಕಟನಾರಾಯಣ ರಂಗಪ್ಪ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಬಿಡ್ಬೇಡಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ವಿಠ್ಠಲ ದೇವರ ಪ್ರಸಿದ್ಧ ದೇವಾಲಯ ಯಾವ ರಾಜ್ಯದಲ್ಲಿದೆ? A Karnataka, B Tamil Nadu, C Maharashtra, D Uttar Pradesh. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಶ್ರೀ ವಿಠ್ಠಲ ಮಹಾಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಶ್ರೀ ವಿಠ್ಠಲಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸಿಲೆಕ್ಟ್ ಮಾಡಿ. महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्रीविठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः। महामन्त्रः प्रणवभूर्भक्तचिन्तापहारकः। स्वक्षेत्रवासी सुखदः कामी भक्तविमोचनः। नारदाधिष्ठितक्षेमो वेणुवादनतत्परः। ॐ श्री विठ्ठलाय नमः।